सकुङ्कुमविलेपनाम् अळिकचुम्बिकस्तूरिकाम् समन्तहसितेक्षणाम् सशरचापपाशाङ्कुशाम् अशेषजनमोहिनीम् अरुणमाल्यभूषाम्बराम् जपाकुसुमभासुराम् जपविधौ स्मरेदम्बिकाम्। अगस्त्य उवाच हयग्रीवदया सिन्धो भगवन् भक्तवत्सल त्वत्तश्रुतमशेषेण श्रोतव्यम् यद्यदस्ति तत् रहस्य नाम साहस्रम् अपि त्वत्तश्रुतं मया इतः परं मे नास्त्येव श्रोतव्यमिति निश्चयः। तथापि मम चित्तस्य पर्याप्तिर्नैव जायते कास्यात्तप्राप्य इत्येव शोचयिष्याम्यहं प्रभो। सूत उवाच किमिदं कारणं ब्रूहि ज्ञातव्यांशोऽस्ति वा पुनः।